नारायणी नमोस्तुते। కంకణం ఎవరు కట్టుకోమన్నా కట్టుకోండి, వద్దన కట్ట. కాకపోతే మాత్రం దీక్ష తీసుకున్న స్వాములు ఎట్లా ఉన్నారో అట్లా ఉండాలి. ఏది కట్టినా ఏ కంకణం కట్టినా అదే. जय भवानी, जय भवानी, जय भवानी। माता माता की जय, दुर्गा माता की जय। माता माता की जय, दुर्गा माता की जय। दुर्गा माता की जय, दुर्गा माता की। अस्मिन् वर्तमानव्यवहारिक चन्द्रमाण प्रभाशिष्मध्ये विश्वावसनासंवत्सरे दक्षिणायने शरदृतौ आश्वयुजमासे शुक्लपक्षे पञ्चम्यां वासरावासरस्सुः लक्ष्मीवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरणे एवं गणाशेषायां शुभतथौ अस्य देवानस्य गोत्रोद्भवस्य प्रसूरगोत्रोद्भवस्य आर्यवंशोद्भवस्य राजेन्द्रनामस्य दादा धर्मपदस्य लक्ष्मीनामयस्य तत्पुत्रस्य नित्यानामयस्य निवासनामयस्य मदनम्म नामयस्य प्रमीला नामयस्य यादगिरि नामयस्य सहकुटुम्बानां परशुरगोत्रोद्भवस्य मुदामोत्रोद्भवस्य तिरुपति नामयस्य राहुल नामयस्य रोहित नामयस्य माधुः सत्यमा नामयस्य सहकुटुम्बानां परशुरगोत्रोद्भवस्य मुदामोत्रोद्भवस्य तिरुपति नामयस्य दाता धर्मपतिस्य स्वप्ना नामयस्य राहुल नामयस्य रोहन नामयस्य माधुः सत्यमा नामयस्य सहकुटुम्बानां परशुरगोत्रोद्भवस्य मुदामोत्रोद्भवस्य मोहन नामयस्य दाता धर्मपतिस्य ममता नामयस्य तत्पुत्रिकस्य हिन्दू नामयस्य माधुः लक्ष्मी नामयस्य सहकुटुम्बानां परशुरगोत्रोद्भवस्य आग्रगोत्रोद्भवस्य रावण नामयस्य दाता धर्मवतीस्य राणी नामयस्य तत्पुत्रस्य श्रीचन्द्र नामयस्य गणेश नामयस्य मातुः सरोजा नामयस्य सहकुटुम्बानां परशुरगोत्रोद्भवस्य आग्रगोत्रोद्भवस्य सम्पत् नामयस्य मौनिका नामयस्य तत्पुत्रस्य अजय नामयस्य मातुः सरोजा नामयस्य सहकुटुम्बानां परशुरगोत्रोद्भवस्य आग्रगोत्रोद्भवस्य ऐलेश नामयस्य लक्ष्मी नामयस्य तत्पुत्रस्य तापसी नामयस्य धनुष नामयस्य सहकुटुम्बानां गोत्रोद्भवस्य मार्गुलवंशोद्भवस्य श्रीनिवास नामयस्य अमूल्य नामयस्य मन्विसाय नामयस्य अचला नामयस्य सहकुटुम्बानां जननीय कैलासवंशोद्भवस्य सम्मया नामयस्य लक्ष्मी नामयस्य तत्पुत्रस्य गणेश नामयस्य धाता धर्मपतिनामयस्य सरिता नामयस्य गौतमराज नामयस्य मृणालिका नामयस्य सहकुटुम्बानां चन्दुलगोत्रोद्भवस्य चलुवंशोद्भवस्य किरण कुमार नामयस्य धाता धर्मपतिनामयस्य अनिता रेड्डी नामयस्य चेत्रा नामयस्य अन्वेषण नामयस्य सहकुटुम्बानां जन्नुलगोत्रोद्भवस्य चलुवंशोद्भवस्य राजेन्द्र रेड्डी नामयस्य सुनीता नामयस्य हर्षित रेड्डी नामयस्य सहकुटुम्बानां परशुरगोत्रोद्भवस्य परवंशोद्भवस्य रविकुमार नामयस्य दाता धर्मपतिनामयस्य ममता नामयस्य तत्पुत्रस्य श्रीराम नामयस्य सात्विक नामयस्य सहकुटुम्बानां चण्डीश्वर गोत्रोद्भवस्य नय्याल वंशोद्भवस्य प्रभाकर नामयस्य ऋत्विक नामयस्य विश्व नामयस्य सहकुटुम्बानां वल्लाल वंशोद्भवस्य मल्लिकार्जुन नामयस्य दाता धर्मपतिनामयस्य अंजलि देवी नामयस्य सहकुटुम्बानां परशुरगोत्रोद्भवस्य मुदाम वंशोद्भवस्य तिरुपति नामयस्य सुलोचना नामयस्य तत्पुत्रस्य राजेश नामयस्य सहकुटुम्बानां परशुरगोत्रोद्भवस्य चुक्का वंशोद्भवस्य प्रवीण नामयस्य सुमा नामयस्य तत्पुत्रस्य अर्जुन नामयस्य चक्कणी नामयस्य मातुः पद्मा नामयस्य सहकुटुम्बानां परशुरगोत्रोद्भवस्य मुदा वंशोद्भवस्य मधु नामयस्य दाता धर्मपतिस्य लता।